ओम श्रीगुरुभ्यो नमः हरिः ओम नेत्राजम्यः मुत्तिष्ठन्नवद्वशाचः ये देवं बालकाः ये तेषां विरोधेन ब्रह्मकर्मन्मार्वेदं भोः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् तमो ज्योतिरसंवृतं ब्रह्ममुहूर्तोत्सवम् श्री भगवदाभ्यो श्री मुहूर्ते श्री महाविष्णुराज्ञेय प्रवर्तमानस्य अद्य ब्रह्मणः विद्यापराध्ये श्वेतवराहकल्पे वैवस्वतनन्तरे कलियुगे वर्तमानमादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानेन श्रीप्लवनासंवत्सरे सुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकर्णे एवं गुणविशेषनिष्ठाय मत्स्यान्वयस्य देवांश गोत्रस्य नाम्नस्य गौतमसुगोत्रस्य भोग्यवजङ्गमण्डलामाचरणस्य लक्ष्मीनरसिंहनाम्नस्य गोपालाचार्यस्य सत्यवतीनाम्नस्य यामिनीनाम्नस्य धामिनीनाम्नस्य सहकुटुम्बानां गौतमसुगोत्रस्य कृष्णमाचार्यस्य श्रीदेवनाम्नस्य ऐश्वर्यनाम्नस्य हैमन्त्राम्नस्य सहकुटुम्बानां ब्रह्मर्षिगोत्रस्य अमरदेवनाम्नस्य कल्याणनाम्नस्य अक्षितलक्ष्मीनाम्नस्य रजिकानाम्नस्य सहकुटुम्बानां नादनगोत्रस्य अशोकचरणनाम्नस्य लक्ष्मीबाईनाम्नस्य सन्तोषकुमारनाम्नस्य नवज्योतिनाम्नस्य कार्तिकेयनाम्नस्य भानुप्रियनाम्नस्य स्वातिनाम्नस्य सहकुटुम्बानां पुनेलगोत्रस्य अशोकनाम्नस्य रूपारेणाम्नस्य कौशिकनाम्नस्य तोरनाम्नस्य सहकुटुम्बानां सुवर्णशिवगोत्रस्य चन्द्रमूर्तिनाम्नस्य वैशाल्यनाम्नस्य सहकुटुम्बानां पालवलगोत्रस्य वेङ्कटरमणारेड्डिं श्रीजयं सायमनसं सायमानन्दनं दयाकुटुम्बानां जलसालगोत्रस्य नारायणनाम्नस्य अन्नपूर्णानां कृष्णसायनं दयाकुटुम्बानां पालकुलगोत्रस्य कृष्णरेड्डिनाम्नस्य उमानाम्नस्य सायिप्रथमरेड्डिनाम्नस्य दयाकुटुम्बानां एकनूरुगोत्रस्य शरच्चन्द्ररेड्डिं सुप्रियंस्य भगवान् रेड्डिनाम्नस्य शोभानाम्नस्य सहकुटुम्बानां पुरुषनालगोत्रस्य हर्षवर्धन रेड्डिनाम्नस्य मनीषानाम्नस्य नरसिंहारेड्डिनाम्नस्य विमलदेवनाम्नस्य सहकुटुम्बानां साङ्ख्यगोत्रस्य श्रीशरणनाम्नस्य विजयलक्ष्मणस्य श्रीकान्तनाम्नस्य अनुषनाम्नस्य वर्णिकानाम्नस्य श्रीनाथनाम्नस्य श्रवणदेवनाम्नस्य सहस्रनाम्नस्य सहकुटुम्बानां कश्यपगोत्रस्य मुखे शैसिकनाम्नस्य सोहिनाम्नस्य विकासनाम्नस्य अभिषेकनाम्नस्य सहकुटुम्बानां चिरकुनालगोत्रस्य महिपाल्यगिनाम्नस्य मञ्जुलानाम्नस्य यशवन्तरेड्डिनाम्नस्य कवितानाम्नस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचारणाम्नस्य सुजातानाम्नस्य कृष्णनाम्नस्य बालाजी वेङ्कटनाम्नस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचारणाम्नस्य सुजातानाम्नस्य कृष्णनाम्नस्य बालाजी वेङ्कटनाम्नस्य सहकुटुम्बानां धामत्लगोत्रस्य वेङ्कटरमणानाम्नस्य लक्ष्मीनाम्नस्य सहकुटुम्बानां उपवर्षगोत्रस्य वंशकृष्णनाम्नस्य हेमदानाम्नस्य सहकुटुम्बानां पुरुषनालगोत्रस्य शरच्चन्द्ररेड्डिनाम्नस्य भगवान्नाम्नस्य शोभानां शोभानां सहकुटुम्बानां पुरुषनालगोत्रस्य हर्षवर्धनरेड्डिनाम्नस्य मनीषानाम्नस्य नरसिंहारेड्डिनाम्नस्य सुमतिनाम्नस्य सहकुटुम्बानां साङ्ख्यगोत्रस्य श्रीशरणनाम्नस्य विजयलक्ष्मणस्य श्रीकान्तनाम्नस्य अनुषानाम्नस्य वर्णिकानाम्नस्य श्रीनाथनाम्नस्य श्रवणदेवनाम्नस्य सहस्रनाम्नस्य सहकुटुम्बानां कश्यपगोत्रस्य मुखे शैसिकनाम्नस्य सोनिनाम्नस्य विकासनाम्नस्य अभिषेकनाम्नस्य सहकुटुम्बानां चिरकुनालगोत्रस्य महिपाल्यगिनाम्नस्य मञ्जुलानाम्नस्य यशवन्तरेड्डिनाम्नस्य कवितानाम्नस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचारणाम्नस्य सुजातानाम्नस्य कृष्णनाम्नस्य बालाजी वेङ्कटनाम्नस्य सहकुटुम्बानां धामत्लगोत्रस्य वेङ्कटरमणानाम्नस्य लक्ष्मीनाम्नस्य सहकुटुम्बानां अवनसगोत्रस्य वंशकृष्णनाम्नस्य हेमदानाम्नस्य सहकुटुम्बानां पैतृकमहर्षिगोत्रस्य विजयकुमारनाम्नस्य कल्याणनाम्नस्य विजयकुमारस्य कल्याणनाम्नस्य विष्णुवर्णिका श्रीवान् सूर्यानन्दः सहकुटुम्बविकलक्षेत्रगोत्रस्य विकासान्यस्य पावनीनाम्नस्य लक्ष्मीनाम्नस्य वैभवनाम्नस्य सहकुटुम्बानां मिगुलपालगोत्रस्य मल्लेशनाम्नस्य नागवनीनाम्नस्य परमेश्वरनाम्नस्य साहित्यनाम्नस्य माधवनां सहकुटुम्बानां विपालगोत्रस्य नागवेङ्कटसञ्जीवनाम्नस्य मोनिकानाम्नस्य गान्धीजन रामनाम्नस्य वेङ्कटरावनाम्नस्य श्यामरावनाम्नस्य सहकुटुम्बानां पैडुपालगोत्रस्य बाबू रावणाम्नस्य शिवकुमारनाम्नस्य कृष्णकर्णाम्नस्य विनय कार्तिकनाम्नस्य दीप्ति नारायणाम्नस्य
प्रियानंदस्य रोहितानंद सहकुटुम्बानां पशुपतिनगरगोत्रस्य सत्यनारायण वंश चंद्रकरण नवीन कुमार वंश सुनील सहर्षं लक्ष्मीनारायण सहकुटुम्बानां यालकुलगोत्रस्य मोहन रेड्डी नाम्यस्य वाणी नाम्यस्य ऋषिकेश रेड्डी नाम्यस्य सहकुटुम्बानां चरुकुमारगोत्रस्य वेणुगोपाल रेड्डी नाम्यस्य उमादेवी नाम्यस्य हर्षवर्धन रेड्डी नाम्यस्य हरिवर्धन रेड्डी नाम्यस्य सहकुटुम्बानां पशुपतिनगरगोत्रस्य शिवप्रसाद नाम्यस्य स्वाति नाम्यस्य चौर्यतेज नाम्यस्य गोपाल नाम्यस्य वेंकटरमण भारद्वाज गोत्रस्य फलिता नाम्यस्य शेषु नाम्यस्य वेंकट श्रीकांत झाकुड़मन कौंडिन गोत्रस्य नरेंद्र गौंड अनिता नाम्यस्य श्रीधर गौंड सतीश गौंड सुचरिता नाम्यस्य आदित्य गौंड कृतिका नाम्यस्य विनय कुमार गौंड अवंतिका झाकुटुंबानां कौंडिन गोत्रस्य श्रीधर गौंड राधिका नाम्यस्य सौम्य नाम्यस्य विजय साई गौंड श्राव्यानंद कुटुंबानां कौंडिन्य गोत्रस्य नागभूषणं गौंडस्य स्वरूपिणं साहित्य गौंडस्य संगीतानंद कुटुंबानां जगदावरण गोत्रस्य वेंकटरमणमूर्ति नाम्यस्य अरुणानंदस्य प्रवीणानंद कुटुंबानां जगदावरण गोत्रस्य वेंकटरमणमूर्ति नाम्यस्य अरुणानंदस्य फाल्गुनीनं सहकुटुंबानां रामानंद गोत्रस्य संदीपनंदस्य श्रावणानंद श्रेयांसानंद कुटुंबानां अस्पंद ब्रह्मर्षि गोत्रस्य नागराज नाम्यस्य श्रीलतानंद शिवकुमार नाम्यस्य आकांक्षानंद कुटुंबानां मिथुनकुल गोत्रस्य ईश्वर रावणं सत्यवती नाम्यस्य लोकेशनंद नंदितानंद गुरुचरणंद मीरानंद किशोरनंद श्रीलतानंद निखिलानंद निकितानंद गांधीनंद नीतुकुमारनंद निधि श्रीनंद कुटुंबानां मातेश गोत्रस्य सूर्यनारायणमूर्तिनंद करुणश्रीनंदस्य सहकुटुंबानां कौंडिन्य गोत्रस्य कनकराजु नाम्यस्य सीता नाम्यस्य रक्तकर्ण साई रक्षितानंद सहकुटुंबानां दक्षिण महामूल गोत्रस्य शंकर नाम्यस्य लक्ष्मीदेवी नाम्यस्य मनोहर नाम्यस्य भानुशैल नाम्यस्य मीरानंद गौतम नाम सहकुटुंबानां मार्कण्डेय गोत्रस्य अक्षता राव नाम्यस्य सौवर्णा नाम्यस्य महेंद्र थिरेदानंद सहकुटुंबानां दुर्गस गोत्रस्य सांबशिव दीपक नाम्यस्य शैलजा नाम्यस्य श्राव्य नाम्यस्य श्रुति नाम्यस्य प्रभादेवी नाम सहकुटुंबानां प्रतिष्ठा महर्षि गोत्रस्य साईनिशंद श्रावण श्रीहनुमंत कुटुंबानां मार्कण्डेय गोत्रस्य राममोहन रावणं रेणुकानंद साई प्रक्षानं प्रीतिनंद कुटुंबानां छंदकुल गोत्रस्य संतोष कुमार रजितानंद वेंकटरमण कुटुंबानां गौतम गोत्रस्य पट्टाभिरामस्य राम अनिल नाम्यस्य कुटुंबानां आत्रेय गोत्रस्य एय वंशीयस्य लक्ष्मी दिव्यानंद लक्ष्मी प्रख्यानंद कुटुंबानां लिवरोल गोत्रस्य रवींद्रनाथ रेड्डी सुभाष निहार रेड्डी कार्तिक रेड्डी राम सुब्रह्मण्य नागलक्ष्मण सहकुटुंबानां कैसवर्ष गोत्रस्य अनुज नाम्यस्य विशानंद कुटुंबानां कश्यप गोत्रस्य प्रवीण कुमार नाम्यस्य उमा नाम्यस्य ऋत्विक नाम्यस्य मानसनं कुटुंबानां मुत्तमेळ गोत्रस्य सरोजिनीबाई नाम्यस्य भाग्य नाम्यस्य श्रीनिवास नाम्यस्य कविता सिद्धार्थनं सहस्रनं कुटुंबानां चौडा इंदिराभाई नाम्यस्य मोहन शिवकुमार कुटुंबानां पुली गोत्रस्य राजेंद्र नाम्यस्य निर्मला नाम्यस्य नितीश नाम्यस्य प्रणेश कुटुंबानां कोसार गोत्रस्य अभिषेक नाम्यस्य रेणुका नाम्यस्य अजय नाम्यस्य रेयंश नाम्यस्य कुटुंबानां भारद्वाज गोत्रस्य अतुषा नाम्यस्य उमा नाम्यस्य विनायक कुटुंबानां पशुपति अशोक कुमार नाम्यस्य शारदा नाम्यस्य हरीश नाम्यस्य विक्टोरिया नाम्यस्य दिया नाम्यस्य स्निग्धा नाम्यस्य सहकुटुंबानां पांडवर गोत्रस्य बालकृष्ण नाम्यस्य मंजुला नाम्यस्य नीरजा नाम्यस्य तेजस्वी नाम्यस्य मेधस्वी नाम्यस्य देवांश सहकुटुंबानां सोगार्ल गोत्रस्य दयानंद यादव नाम्यस्य वरलक्ष्मी नाम्यस्य वाणी सुनंदा नाम्यस्य नागराजु यादव नाम्यस्य सहकुटुंबानां पुलमार गोत्रस्य रोशन नाम्यस्य इंदू नाम्यस्य अक्षिता नाम्यस्य निष्ठा नाम्यस्य सहकुटुंबानां कन्नगोल गोत्रस्य साई किरण नाम्यस्य प्रतिभा नाम्यस्य षण्मुखानंद सहकुटुंबानां भारद्वाज गोत्रस्य रत्न बालराज नाम्यस्य संजय रणनाम्यस्य ऐश्वर्य हंसदान कार्तिकराज सहकुटुंबानां कार्तिकेय राज नाम्यस्य सहकुटुंबानां
अन्नदग्निगोत्रस्य शङ्कररावनाम्नस्य शोभा राणीनन्दस्य शिवकुमारनाम्नस्य राधिकानाम्नस्य गायत्रीनाम्नस्य महेशनाम्नस्य श्रियानाम्नस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य जयराम गौडनाम्नस्य राणीनाम्नस्य अरुणकुमारनाम्नस्य निकितानाम्नस्य हर्षवर्धनाम्नस्य सहकुटुम्बानां चन्द्रपालगोत्रस्य हरेश प्रसाद रेड्डिनाम्नस्य ज्योतिनाम्नस्य विजयेन्द्र प्रसाद रेड्डिनाम्नस्य विनीत प्रसाद रेड्डिनाम्नस्य सहकुटुम्बानां परशुराम गोत्रस्य जयकुमारनाम्नस्य लतादेवीनाम्नस्य आर्द्रानाम्नस्य आर्यनाम्नस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासुगौडनाम्नस्य काव्यानाम्नस्य प्रणवीनाम्नस्य यशस्वीनाम्नस्य सहकुटुम्बानां हनुमन्त रावणाम्नस्य लक्ष्मीनाम्नस्य भारतनाम्नस्य स्वातिनाम्नस्य रुक्मिणीनाम्नस्य आदित्यानाम्नस्य सहकुटुम्बानां मुद्रुपालगोत्रस्य सुधाकर रेड्डिनाम्नस्य सरोजनाम्नस्य वंशीकृष्णाम्नस्य हरिद्विजानां विवेनाम्नस्य मयूखानां सहकुटुम्बानां टङ्कुटोरिगोत्रस्य वरुण कुमार रेड्डिनाम्नस्य सुष्मन् धर्मिहानाम्नस्य मदन मोहन रेड्डिनाम्नस्य भूलक्ष्मी देवानां सहकुटुम्बानां कौण्डिन्यगोत्रस्य धनचक्रगौडनाम्नस्य राजेश्वरीनाम्नस्य हर्षवर्धन गौडम सहकुटुम्बानां सनातन गोत्रस्य सिद्धार्थनाम्नस्य प्रियदर्शनी शोभा राणीनाम्नस्य सहकुटुम्बानां मधुनाल गोत्रस्य रामगोपाल रेड्डिनाम्नस्य श्रावणीनाम्नस्य गोवर्धन रेड्डिनाम्नस्य विजयलक्ष्मी सहकुटुम्बानां मार्कण्डेय गोत्रस्य वेणुगोपालनाम्नस्य वालेश्वराम्नस्य विनीताम्नस्य प्रत्यक्षनाम्नस्य सहकुटुम्बानां कोमुनोल गोत्रस्य अच्युत रेड्डिनाम्नस्य पद्मनाम्नस्य राजेश रेड्डिनाम्नस्य नन्दनाम्नस्य सहकुटुम्बानां पेदवाल गोत्रस्य रविशंकरनाम्नस्य रजनीनाम्नस्य महेश्वरनाम्नस्य विजयलक्ष्मणाम्नस्य सहकुटुम्बानां विशिष्टगोत्रस्य विश्वनाथ रवीन्द्रनाम्नस्य निर्मलानाम्नस्य अभिजितनाम्नस्य सहकुटुम्बानां भारद्वाजगोत्रस्य मदनाम्नस्य निखिलानाम्नस्य सहकुटुम्बानां भारद्वाजगोत्रस्य मधुनारायणाम्नस्य निखिलानाम्नस्य सहकुटुम्बानां काश्मीरगोत्रस्य रमादेवीनाम्नस्य मनोदयनाम्नस्य सूर्यरावनाम्नस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लम राजशर्मानाम्नस्य मीनाक्षी देवीनाम्नस्य तेजस्विनाम्नस्य सहकुटुम्बानां टङ्कुटोलगोत्रस्य संतोष शेट्टिनाम्नस्य शश्रीनाम्नस्य हंसिन रेड्डिनाम्नस्य प्रचेत रेड्डिनाम्नस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य वसन्तगौडनाम्नस्य साहित्यनाम्नस्य देवान्यगौड दक्षिणगौड सावित्रीनाम्नस्य सहकुटुम्बानां मुनिगोलगोत्रस्य वीर प्रवीण रेड्डिनाम्नस्य चैतन्यनाम्नस्य आरुष्टाम्नस्य निर्वाणाम्नस्य सहकुटुम्बानां शिवगोत्रस्य संदीप कुमारनाम्नस्य स्टेल्लानाम्नस्य सूर्यकुमारनाम्नस्य कार्तिकेयनाम्नस्य सहकुटुम्बानां नागेन्द्र महाशिवगोत्रस्य रजत कुमारनाम्नस्य मनीषानाम्नस्य रेणुकानाम्नस्य धीरनाम्नस्य ध्रुवनाम्नस्य गौतम कुमारनाम्नस्य सहकुटुम्बानां गौतमगोत्रस्य फणिकुमारनाम्नस्य सौजन्यनाम्नस्य वेङ्कटनागरतीर्थनाम्नस्य सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रनाम्नस्य सुरेखानाम्नस्य शिवरामकृष्णप्रसन्नाम्नस्य बालाजीप्रसन्नकलावतनाम्नस्य सहकुटुम्बगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनाम्नस्य वाणीनाम्नस्य सृजनवर्मनाम्नस्य लक्ष्मीश्रुतिनाम्नस्य यानाम्नस्य सहकुटुम्बानां वसिष्ठगोत्रस्य वेङ्कटसोमराजनाम्नस्य शिल्पानाम्नस्य दियानाम्नस्य अर्जुनाम्नस्य सहकुटुम्बानां मुडावतगोत्रस्य महेशनाम्नस्य शारदानाम्नस्य सुवर्णाम्नस्य मीनाक्षीनाम्नस्य सहकुटुम्बानां
कुटुंबगोत्रस्य वेङ्कटकृष्णमूर्तिनन्दिस्य वीरवाणिनन्दिस्य दाक्षिणानन्द हिमबिन्दुनन्द हरकुटुम्बन श्रीवत्सलगोत्रस्य जगन्मोहन रावणन्दिस्य भावननन्दिस्य साईमानसनन्दिस्य भारतीनन्द हरकुटुम्बन राजनगोत्रस्य श्रीकल्याणनन्दिस्य उदाहरण श्रीवैष्णवनन्द हरकुटुम्बन श्रीनवलगोत्रस्य अश्विन रेड्डिनन्दिस्य पावनिनन्दिस्य टीना रेड्डिनन्दिस्य दयान रेड्डिनन्दिस्य हरकुटुम्बन बेदलगोत्रस्य रागेश्वरनन्द हरकुटुम्बन कोनगोत्रस्य दुर्गा प्रसादनन्दिस्य सुब्बलक्ष्मीनन्दिस्य जयश्वरन वेङ्कट साई कुमारनन्दिस्य श्यामिका गौरी प्रियानन्दिस्य सहकुटुम्बानां सुवर्णसगोत्रस्य अग्निमित्रानन्दस्य श्रुतिनन्दस्य आरुष्टनन्दस्य ज्ञानेश्वरनन्दस्य रत्नमालानन्दस्य सहकुटुम्बानां परिगोत्रस्य अरुणकुमारनन्दस्य भगीरथस्य गुणवर्धनस्य सहकुटुम्बानां परिगोत्रस्य अनिल कुमारनन्दस्य सत्यस्वप्न सुरेश सुभाषकरण चंद्रकरानंद सहकुटुंब श्रीकुलगोत्रस्य मोहन रेड्डिनन्दस्य उचितानन्दस्य श्री लवनीतनन्दस्य श्री लक्ष्मणनन्दस्य राजा रेड्डिनन्दस्य सहकुटुम्बानां गौंडलगोत्रस्य रंगले गौंडनन्दस्य मंगमानस्य साईरामगुडु तुलसीनन्दस्य सहकुटुम्बानां चंद्रशेखरगोत्रस्य वेंकटगुरुचरण कार्तिकनन्दस्य मधुरिमानन्दस्य महालक्ष्मीस्य आयुधस्य श्री श्रीनिवासराव सत्यवादिनन्दस्य सहकुटुम्बानां कापडवेणुगोत्रस्य राधयानन्दस्य अंजम्मानन्दस्य कृष्णानन्दस्य गंगामणस्य श्रीकरानन्दस्य मुरळीनन्दस्य ज्योत्सरानन्दस्य सहकुटुम्बानां पच्चिकामगोत्रस्य राधाकृष्णनन्दस्य ममतानन्दस्य दीपकनन्दस्य वैशालीनन्दस्य वेङ्कटरावनन्दस्य लीलानन्दस्य सहकुटुम्बानां धनगोत्रस्य रंजितकुमारनन्दस्य प्रियांकानन्दस्य अव्यानन्दस्य आर्यनन्दस्य सहकुटुम्बगोत्रस्य रामसोमेश्वररावनन्दस्य सुजातानन्दस्य सहकुटुम्बानां बुद्धनागुलब्रह्मणगोत्रस्य शिवकुमाररामस्य भवानीनन्दस्य विवेककुमारस्य श्रुतिनन्दस्य सहकुटुम्बानां पुण्यमूलगोत्रस्य कोटेश्वररावनन्दस्य शेषकुमारनन्दस्य वेङ्कटसाईनन्दस्य हर्षितानन्दस्य सहकुटुम्बानां सुरगोत्रस्य साईकिरणनन्दस्य हेमलतानन्दस्य बद्धानन्दस्य शैलजानन्दस्य सहकुटुम्बानां बसवलेडुगोत्रस्य श्रीकान्तनन्दस्य ममतानन्दस्य श्रेयानन्दस्य मुकुन्दनन्दस्य अनुराधानन्दस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य श्रीनिवासराजनन्दस्य कृष्णकुमारनन्दस्य ऋषिकेश श्रीलक्ष्मणनन्दस्य सहकुटुम्बानां श्रीधरगोत्रस्य चंद्रशेखर रेड्डिनन्दस्य माधुरीनन्दस्य साईकृष्णरेड्डिनन्दस्य वंशीकृष्णरेड्डिनन्दस्य वज्रमानं सहकुटुम्बानां बालदेवगोत्रस्य पुल्लयनन्दस्य हेमलतानन्दस्य सिद्धार्थ साईचन्द्रनन्दस्य भार्गवीनन्दस्य चारुहासन सूर्यतेजानन्दस्य सहकुटुम्बानां सूर्यतेजानन्दस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य श्रीधरगौडनन्दस्य रचयितानन्दस्य हर्षवर्धननन्दस्य परिणयानन्दस्य सहकुटुम्बानां जयशेट्लगोत्रस्य प्रभाकररेड्डिनन्दस्य वाणिश्रीनन्दस्य नाग ईश्वररेड्डिनन्दस्य सहकुटुम्बानां एल्लशेट्लगोत्रस्य प्रभाकररेड्डिनन्दस्य वाणिश्रीनन्दस्य नाग ईश्वररेड्डिनन्दस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य प्रदीपनन्दस्य पद्मावतीनन्दस्य वसन्तीनन्दस्य बालमहेश्वरनन्दस्य सहकुटुम्बानां केनवलगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य मणीश्वरनन्दस्य सात्विकनन्दस्य मन्त्रिकनन्दस्य मनम्मानन्दस्य सहकुटुम्बानां बालकैगोत्रस्य सोमयानन्दस्य रूपादेवीनन्दस्य शरण्यानन्दस्य नितीशानन्दस्य लिनेशानन्दस्य कौंडिन्यमुनिगोत्रस्य पतंगी नरसिंहानन्दस्य सुमित्रानन्दस्य लक्ष्मीपतिनन्दस्य गीतानन्दस्य वेदानन्दस्य आराध्यानन्दस्य सहकुटुम्बानां पुलिगोत्रस्य दೊಡ್ಡ वेङ्कटेश्वरनन्दस्य
वेङ्कटरत्ननन्दिस्य रमेशनन्दिस्य सहकुटुम्बानां सनातनगोत्रस्य श्रीनिवासनन्दिस्य पूर्णिमानन्दिस्य राहुलनन्दिस्य रम्यशरणं सहकुटुम्बानां परिवारगोत्रस्य अमरेन्द्ररेड्डंस्य लिङ्गारेड्डंस्य वसुमतीनस्य विजयभास्कररेड्डंस्य हरिप्रियं तन्वीरेड्डंस्य मन्वीरेड्डं सहकुटुम्बं लेखगोत्रस्य कुमारबाबुनन्दिस्य प्रशान्तिनंस्य यजुर्वेदकुमारंस्य वेङ्कटरमणनन्दिस्य आनन्दमानं सहकुटुम्बं सुधीष्णसूर्यगोत्रस्य नागभूषणंस्य ललितानन्दिस्य वीरेन्द्रनन्दिस्य सुमनश्रीनन्दिस्य आशिषनन्दिस्य अनीशनन्दिस्य आद्यानन्दिस्य अयनसन्दिस्य सहकुटुम्बानां ओम श्री भगवताग्नेय भगवत्प्रीत्यर्थं प्रातः संध्यान्तरे देवी पूजा करिष्ये। ओम ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वासाधिके शरण्ये त्र्यम्बके देवी नारायणवस्ते श्रीमात्रे ध्यायामि। ध्यानं समर्पयामि आवाहयामि सिंहासनार्थं मक्षितां समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि शुद्धोदकस्नानं समर्पयामि श्रीमात्रे वस्त्रे यज्ञार्थं पुष्पाणि समर्पयामि श्रीमात्रे नमः। ओम श्रीमात्रे नमः। यज्ञोवेदार्थं अलङ्करणार्थं मक्षितां समर्पयामि श्रीमात्रे नमः। नानाविधवर्णपत्रस्य पूजां च कुङ्कुमार्चनं करिष्ये। ओम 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 प्रकृत्यै नमः विकृत्यै नमः विद्याय नमः श्रद्धाय नमः विभूत्यै नमः श्रद्धे नमः परमात्मकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः सुधये नमः स्वाहाय नमः स्वधाय नमः स्वधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्मे नमः नित्यपुष्टाय नमः विभावर्त्ये नमः आदित्ये नमः नित्ये नमः दीत्याय नमः वसुधाय नमः वसुधारिण्ये नमः कमलाय नमः कान्ताय नमः कामाक्षे नमः क्रोधसम्भवाय नमः अनुग्रहप्रदाय नमः बुद्धये नमः अनघाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्ताय नमः तुष्टये नमः दारिद्र्यनाशिन्ये नमः वेदपुष्करण्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रियाय नमः भास्कर्ये नमः बिल्वन्नयाय नमः हरारोहाय नमः तस्मिन्याय नमः सुन्दराय नमः उदाराङ्गाय नमः हरिण्ये नमः हेमवर्ण्ये नमः नरदान्यगत्ये नमः सिद्धये नमः श्रेणस्वाम्याय नमः भवेशदानन्दाय नमः वरलक्ष्म्यै नमः वसप्रदाय नमः हिरण्यप्रागाय नमः समुद्रधन्याय नमः विजयाय नमः देव्यै नमः विष्णुवक्यस्थिरसिताय नमः नारायण समाश्रिताय नमः दारिद्र्यसंसिन्याय नमः सर्वोपद्रववारिण्ये नमः दुर्गाय नमः महाकाल्ये नमः ब्रह्मा विष्णुदेवात्मिकाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नमः। ओम केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकृष्णाय नमः अर्जुनाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अद्वक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः। ओम श्रीमात्रे नमः। नानाविधपरिमलपत्रस्य पूजां च कुङ्कुमार्चनं समर्पयामि धूपम् ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां इन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्दे जङ्गामस्वं पुरुषानहम् अश्वपूर्वान् ददमद्याम् अस्यादप्रबोधिनीं यं देवीमुपह्वये श्रीर्मा देवीशतां कांसो अस्मितां हिरण्यप्राकारामाद्रान्वन्तीं कृतां तर्पयन्तीं
अभ्येस्थितान् पद्मवर्णान् तामिह वाह्वये श्रियं इन्द्रां प्रभासामि ससा ज्वलन्ति श्रियं लोके देवदष्टां रारां तां पद्मिनीन्तरणमहं प्रपद्ये लक्ष्मीर्मेण सदां दामिरुणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्थो वृक्षोऽध बिल्वः तस्य फलानि तपसानुदन्तु मायान्तराया शवास्य अलक्ष्मीः वै त्वमां देवतगः कीर्तिश्च मन्नाथः तादुर्भूतोऽस्मिरास्तेऽस्मिन् कीर्तिमृत्युं ददातु मे मृत्युवासामलां ज्येष्ठामलक्ष्मीर्याम्यहम् अभूतिमसमृद्धिं च सर्वाण्यत्तदा मे गृहात् अन्तर्द्वारान्धराजदृशा नित्यपुष्टाङ्गरेशनिमीश्वरेकुं सर्वभूतानां तामिहोपह्वये श्रियं श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु मनसः काममागोचं वाचः सत्यमसीमहि वसूनागं रूपमन्नस्य मये श्रीयतामितः कथमेन प्रजा भूतामि सम्भवकर्तमाम् एवं वासे मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदममावह आर्द्रां यकरिणीं यष्टिं पिङ्गलां पद्ममालिनीम् इन्द्रां हिरण्मयीं लक्ष्मीं जातवेदममावह ताम् आवह जातवेदो वेदो लक्ष्मीमपगामिनीं यस्याभिरण्यं प्रबोधं गावो दास्योस्व अन्निन्देयं पुरुषानहम् इदते प्रेतो भूत्वा जुहुयादाज्यमन्नहं त्रियः पञ्चदशच्छन्दः श्रीकामस्ततञ्जपेतु आनन्दः कर्तमस्येव चिक्लीत इति विश्रुताः अशयस्ते त्रयः पुत्राः यन्त्री देवी देवता वर्तमानने पद्ममुरो पद्माक्षि पद्मसम्भवे त्वम् अम्भयस्वपद्माक्षि येन सौख्यं लभाम्यहम् अस्मदायि च बोधायि न दायि महाजने धनं मेक्षतां देवी सर्वकामादसितये पुत्रपौत्रधनं धान्यं मस्तस्वाजा विवरणं प्रजानां भवति माता आयुष्मन्तं करोतु मां चन्द्रावां लक्ष्मीमीशानां सूर्याभां प्रियमेश्वरे चन्द्रसूर्याग्नि सर्वावं श्रीमहालक्ष्मीमुपास्महे धनमग्धनं वायुर्धनं सूर्योधनं वधो धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्मिते वैनते यशोमं दिवसोमं दिवदुरुद्रः स्वमन्दनस्तु सोमिनो चन्द्रदातु सोमिने न क्रोधो नदमात्सर्यं न लोभो न शुभामतिः भवन्ति ऋतपञ्जानां भक्तानां श्रीसोक्तं जपेत्सदा वरसन्तु देवि भावरदिवो अभ्रश्च विद्युतः प्रोहन्तु ते सर्वबीजान्यवब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदाय दाक्षी विस्वस्ति विष्णुमनोगोले पद्माजपद्मं ईदन्निरत्सां व्यासा पद्मादनस्ता विपुलकटितटी पद्मवर्ता यदाक्षी गम्भीरावर्तना विस्तनभरणमिता शुभ्रवस्त्रोत्तरीयां लक्ष्मीं दिव्ये गजेन्द्रैर्महीघनगदिजैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता नवसद्गृहे यजमानस्य गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रलातनयां श्रीरङ्गतां ऐश्वर्यं लोकैकदीपान्तरां श्रीमन्मन्दकटाक्षरत्नब्रह्मेन्द्र गङ्गाधरान्तां त्रैलोक्यकुटुम्बिनीं जलसिजां मन्दें सुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशापास्म हेममुद्राङ्करैर्वहन्ते नवरातनस्तां बालकोटिप्रतिभाञ्जनेत्रां वदेहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये देवी नारायण नमस्ते महादेवी कृष्णे विष्णुपत्नी श्रीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ दिशान्त्यं श्रीमात्रे नमः नानाविधपरिमलपत्रपुष्पपूजां च कुङ्कुमार्चनं समर्पयामि धूपम्
सर्ववेद्ये नमः साक्षात् देवं दर्शयामि नैवेद्यम् ॐ भूर्भुवः स्वः नैवेद्यम् ॐ भूर्भुवः प्रकृति सत्यं वर्तेन परिचिन्तं मृदमस्तं मृदः पश्चं मृदन्नाय सुबनाय सुजानाय सुदानसुमत्यमद्य कानेन मस्तकेन भवत्यं हेमात्रे नमः ताम्बूलार्धं मक्षदानं समर्पयामि हेमात्रे नमः कर्पूरनीराजनम् निराजनदर्शनं निराजनानन्तरं शुद्ध आत्मनेन अर्पयामि ओम नमः मोण्डायादिराजाय महेदाय नमः वयं वै स्वणाय विमहे समयं कामाय मष्टं कामेश्वरो वै सर्वनोतदातुः कुबेराय वै श्रवणाय महाराजाय नमः तद्ब्रह्म ॐ तद्वायुः ॐ तद्धात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोतमः अन्तःषडति भूतेषु गुहायां यतोविश्वमदिशत्वं यज्ञस्त्वं महत्कारसमुद्रस्वगं रुद्रस्वगं विष्णुत्वं ब्रह्मत्वं प्रजापतिबन्धुता वा भोज्यतेरसमृतं ब्रह्मभोर्वो शरणनारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् सर्वविद्यानां सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवमे अस्तु सदा शिवं वेदोक्त सुवर्णदिव्यमन्त्रं समर्पयामि त्रिमात्रे प्रदक्षिण नमस्कार साष्टांग नमस्कार अपराध नमस्कार पूजा समर्पयामि त्रिमात्रे तहेन्द्रियाहीनं भक्तिहीनं परमेश्वरे कोई नमः यादेवरे ओम नमः देवानां समर्पयामि